ನನ್ನ ಹೆಸರು ಅರಿಕೆಟ್ ನಾನು ಎಂಟನೇ ತರಗತಿಯಲ್ಲಿ ಓದುತ್ತಿದ್ದೇನೆ ವಾಸವಿ ವಿದ್ಯಾನಿಕೇತನ್ ಶಾಲೆಯಲ್ಲಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ ಸಹ ನೋ ಸಹನೋ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂ ಸರವಹೈ ತೇಜಸ್ವಿ ಮಾ ಮಾಹೈ शान्तिशान्तिः ॐ पार्थाय प्रतिबोधिताम् भगवता नारायणेन स्वयम् व्यासेन ग्रथिताम् पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीम् भगवतीम् अष्टादशाध्यायिनीम् अम्बत्वा मनुसन्ततामि भगवद्गीते भवद्वेषिणीम् गीते भवद्वेषिणीम् वसुदेवसुतम् देवम् कं स भगवद गीता अथ सप्तदशो अध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयार्विताः तेषां निष्ठा तुका कृष्ण सत्वमः होरचस्तमः सात्विकी राजसी चैव तामसी चेति तां शृणु सत्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धा वयो यम पुरुषो यो यश्रद्ध स एव यजन्ते सात्विका देवान् यक्ष रक्षांसि राजसा निशयन शरीरस्थं भूतग्राम मचेत मैं तरीरस्थं तीद्या सुर निश्चयान आहारस्वी स्थिरा हृद आहारा सात् कट्व ललवण त्युष्ण तीक्षण विदा आहार राजस सेोक भय प्रदा यातयाम्ंगतरस शयत् पलियुषित चिष्ठ भोजनं भोजनंता फलाकाङ्क्षिभिर्यज्ञो विधिदृष्ठो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलन् दम्भार्थमपि चैव यत् इज्यते भरत श्रेष्ठ चैयज्ञौ विद्धिराजसम् विधिहीनम सृष्टार्णम् चक्ष्यते देव द्विज गुरुप्राज्ञा पूजनं शौच मार्जवम् ब्रह्मचर्यमहिंसा च शारीरम् तप उच्यते अनुद्वेग वाक्यम् सत्यं प्रियहितं शयत् स्वाध्यायाभ्यसनं चैव वाङ्मयम् तप उच्यते मनःप्रसाद सौम्यत्वम् क्रियते श्रद्धया परया तक्तं तपस्स्त्रिविधं नरैः अपलाकाक्षिभिर्युक्तै सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्भेण क्रियते तदिह प्रोक्तं राजसैचलमध्रुवम् मूढग्राहेण आत्मनो यत्पीड़य इति यद्दानम् दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानम् सात्विकम् स्मृतम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशो कार पड़ा वस्तु धन्यवाद